लक्ष्मीदेवे नमः इन्द्रकृतमहालक्ष्मी अष्टस्तोत्र इन्द्र उवाच नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपाप हरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववर्दे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आद्यशक्तिमहेश्वरी योगजययोगशम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मातर् महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्सिते जगन्मातर् महालक्ष्मी नमस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः रा, सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदाम् एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्नावरताशुभा